ஸ்ரீமத் பாகவதம் முதல் ஸ்கந்தம் 13வது அத்தியாயம். அத த்ரயோதசோऽध्यायः. சுத உவாச்ச விதுரஸ்தீர்த்தயாத்ராயாं மைத்ரேயாதாத்மனோ கதிம் ஞாத்வா காதாஸ்தினபுரம் தயா வாப்த விவித்சிதः यावत् कृतवान् प्रश्नान् क्षत्ता कौशारवाग्रतः जातैकभक्तिर्गोविन्दे तेभ्यैषोबररामः तं बन्धुमागतं दृष्ट्वा धर्मपुत्रः सहानुजः धृतराष्ट्रो युयुषुश्च सूतशारद्वतप्रुता गान्धारी द्रौपदी ब्रह्मन् सुभद्रा चोत्तरा कृपी अन्याश जामाय पाण्डोर्ज्ञातय ससुता स्त्रियः प्रद्युज्जग्मु प्रकर्षेण प्राणं तन्व इवागतम् अभिसङ्गम्य विधिवत् परिष्वाङ्गभिवादनैः मुमुचु प्रेम बाष्पौघं विरहोत्कण्ठ्यकातराः राजा तमर्हयाञ्चक्रे कृतासानपरिग्रहम् तं भुक्तवन्तं विश्रान्तम् आसीनं सुखमासने प्रश्रयावनतो राजा प्रागतेषां च शृण्वताम् युधिष्ठिर उवाच अपि स्मरत नो युष्मत्पक्षच्छाया समेधितान् विबर्गनाद्विषाज्ञाधेर्मोचिता यत्समातृकाः कया वृत्त्या वर्तितं वत्शरद्भिक्षितिमण्डलम् तीर्थानि क्षेत्रमुख्यानि सेवितानि भूतले भवद्विधा भागवतास्तीर्थभूता स्वयं विभो तीर्थीकुर्वन्ति तीर्थानि स्वान्तस्तेन गताभृता अपि न सुहृतस्तात बान्धवा कृष्णदेवताः दृष्टा श्रुता वा यदवः स्वपुर्यां सुखमासते इत्युक्तो धर्मराजेन सर्वं तत्समवर्णयत् यथानुभूतं क्रमशो विनायदुकुलक्षयम् नन्वप्रियं दुर्विषहं नृणां स्वयमुपस्थितम् नावेदयत् स करुणो दुःखितान् द्रष्टुमक्षमः कञ्चित् कालमता वात्से सत्कृतो देववत्सुकम् भ्रातुर्ज्येष्ठस्य श्रेयस्कृत् सर्वेषां प्रीतिमावहन् अबिभ्रदर्यमादण्डं यथावदगकारिषु यावद्ददार शूद्रत्वं शापाद्वर्षशतं यमः युधिष्ठिरो लब्धराज्यो दृष्ट्वा पौत्रं कुलन्धरम् भ्रातृभिर्लेखपालाभैर्मुमुदे परया श्रिया एवं गृहेषु सक्तानां प्रमत्तानां तदीहया अत्यक्रामदविज्ञातः कालः परमदुस्तरः विदुरस्तदभिप्रेत्य धृतराष्ट्रमभाषत राजन्निर्गम्यतां शीघ्रं पश्येदं भयमागतम् प्रतिक्रिया न यस्येह कुतचित् प्रभो स एव भगवान् कालः सर्वेषां न समागतः येन चैवाभिपन्नोऽयं प्राणैः प्रियतमैरपि जनः सद्यो वियुज्येत किमुतान्यैर्धनादिभिः पितृभ्रातृसुहृत्पुत्रा हतास्ते विगतं वयः आत्मा च जरया ग्रस्तः परगेहमुपाससे अहो महीयसि जन्तु जीविताशायया भवान्
भीमापवर्षितं पिण्डमादत्ते गृहपालवत् अग्निर्निसृष्टो दद्दश घरोधाराश्च दूषिताः कृतं क्षेत्रं धनं येषां तद्धतैरसुभिः कियत् तस्यापि तव देहोऽयं कृपणस्य जिजीविषोः परैत्यनिच्छतो जीर्णो जरया वाससि इव गतस्वार्थमिमं देहं विरक्तो मुक्तबन्धनः अभिज्ञातगतिर्जह्यात् स वै धीरवुदाहृतः यस्वगात् परतो वेह जातनिर्भेद आत्मवान् हृदि कृत्वा हरिं गेहात् प्रव्रजेत् स नरोत्तमः अतो दीचिं दिशं यातु स्वैरज्ञातगतिर्भवान् इतोर्वाक्प्रायशः कालपुंसां गुणविकर्षणः एवं राजा विदुरेणानुजेन प्रज्ञाचक्षुर्बोधित आजमीडः चित्वा स्वेषु स्नेहपाशान्त्रडिम्नो निश्चक्राम भ्रातृसन्दर्शिताद्वा पतिं प्रायन्तं सुबलस्य पुत्री पतिव्रता चानुजगाम साध्वी हिमालयं न्यस्तदण्डप्रहर्षं मनस्विनामिव सत्सम्प्रहारः अजातशत्रुकृतमैत्रो हुताग्निर्विप्रान् नत्वा तिलगो भूमिरुक्मैः गृहं प्रविष्टो गुरुवन्दनाय न चापश्यत् पितरो सौबलिं च तत्र सञ्जयमासीनं पप्रच्छोद्विग्नमानसः गावल्गणे क्व नस्तातो वृद्धो हीनश्च नेत्रयोः अम्बा च हतः पुत्रार्ता पितृव्यक्व गतः सुकृत् अपि मय्या कृतप्रज्ञे हतबन्धुः स भार्यया आसं समानशमलं गङ्गायां दुःखितोपतत् पितर्युपरते पाण्डो सर्वान् सुहृदशिशून् अरक्षतं व्यसनतः पितृव्यो क्व गतावितः सुत उवाच कृपया स्नेहवैक्लव्यात् सूतो विरहकर्षितः आत्मेश्वरमशक्षाणो न प्रत्याहाति पीडितः विमृज्याश्रूणि पाणिभ्यां विस्तप्यात्मानम् आत्मना अजातशत्रुं प्रद्योचे प्रभो पादावनुस्मरन् सञ्जय उवाच नाहं वेदव्यवसितं पित्रोर्वकुलनन्दन गान्धार्या वा महाबाहो मुषितोऽस्मि महात्मभिः अता जगाम भगवान् नारदः सहतुम्बुरुः प्रद्युत्थायाभिवाद्याः सानुजोऽभ्यर्चयन्निव युधिष्ठिर उवाच नाहं वेदगतिं पित्रोर्भगवन् क्व गतावितः अम्बावाहतः पुत्रार्ता क्व गता च तपस्विनी कर्णधारा इव पारे भगवान् भारदर्शकः अता बभाषे भगवान् नारदो मुनिसत्तमः नारद उवाच मा कञ्चन शोचो राजन् यदीश्वर वशं जगत् लोकास्तपाला यस्येमे वहन्ति बलिमीशितुः स संयुनक्ति भूतानि स एव युनक्ति च यथा गावो नसि प्रोतास्तन्त्यां बद्धाः स्वधामभिः वाक्तन्त्यां नामभिर्बद्धा वहन्ति बलिमीशितुः
यथा क्रीटोपस्कराणां संयोगविगमाविह इच्छया क्रीडितुं स्यातां तथैवेष्येच्छया नृणाम् यन्मन्यसे ध्रुवं लोकम् अध्रुवं वा न चोभयम् सर्वथा न हि शोच्यास्ते स्नेहादन्यत्र मोहजात् तस्माज्जह्यङ्गवैक्लव्यम् अज्ञानकृतमात्मनः कथं त्वनाथा कृपणा वर्तेरंस्ते च मां विना कालकर्मगुणाधीनो देहोऽयं पाञ्चभौतिकः कथमन्यांस्तु गोपाये सर्वग्रस्तो यथा परम् अगस्तानि सगस्तानां पदानि चतुष्पदाम् फल्गुनि तत्र महतां जीवो जीवस्य जीवनम् तदिदं भगवान् राजन्नेक आत्मात्मनां स्वदृक् अन्तरोऽनन्तरो भाति पश्यतं माययोरुधा सोऽयमद्य महाराज भगवान् भूतभावनः कालरूपोऽवतीर्णो स्याम भावया सुरत्विषाम् निष्पादितं देवकृत्यम् अवशेषं प्रदीक्षते तावद्योऽयम् अवेक्षध्वं भवेत्यावदिहेश्वरः धृतराष्ट्रसह भ्रात्रा गान्धार्या च स्वभार्यया दक्षिणेन हिमवत ऋषीणामाश्रमं गतः स्रोतोभिः सप्तभिर्यावे स्वधुनि सप्तधा व्यधात् सप्तानां प्रीतये नाना सप्तस्रोतः प्रचक्षते स्नात्वानुसवनं तस्मिन् हुत्वा चाग्निं यथाविधि अभक्ष उपशान्तात्मा स आस्ते विगतैषणः जितासनो जितश्वास प्रत्याहृतषटीन्द्रियः हरिभावनया ध्वस्तरजसत्त्वतमोमलः विज्ञानमात्मनि संयोज्य क्षेत्रज्ञे प्रविलाप्यतम् ब्रह्मण्यात्मानमाधारे घटाम्बरमिवाम्बरे ध्वस्तमाया गुणोदर्गो निरुद्धकरनाशयः निवर्तिता किलाहार आस्ते स्थाणुरिवाचलः तस्यान्तरायो मैवाबुः संन्यस्ता किल कर्मणः स वा आद्यतनात् राजन् परदः पञ्चमेहनी कलेवरं हास्यति स्वं तच्च भस्मी भविष्यति दह्यमानेऽग्निभिर्देहे पत्युपत्नी सहोटजे बहिस्थिता पतिं साध्वी तमग्निमनुवेक्ष्यति विदुरस्तु तथाश्चर्यं निशाम्य कुरु नन्दन हर्षशोकयुतस्तस्माद् गन्तातीर्थनिषेवकः इत्युक्त्वा तारुगत् स्वर्गं नारदः सह तुम्बुरुः युधिष्ठिरो वचस्तस्य हृदि कृत्वा जहाचुचः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नैमिषीयोपाख्याने त्रयोदशोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।